प्रातिपदिकं गौरी इत्येव नाम वस्तुतः गौरा इति प्रातिपदिकं तस्य स्त्रीत्वविवक्षायां षित् गौरादिभ्यश्च इति सूत्रेण ङीष् इति कश्चन प्रत्ययः भवति स्त्री नाम स्त्रीत्वरूपे अर्थे तेन गौरा इति भवति गौरा इत्यत्र अकारस्य लोपः भवति यस्य इति च इति सूत्रेण उच्यते तेन अकारस्य लोपे गौरी इति ईकारान्तं प्रातिपदिकं सम्पद्यते अस्मात् प्रातिपदिकात् प्रथम द्विवचनविवक्षायाम् औ प्रत्यये कृते गौरी औ इति अवस्था तिष्ठति इदानीं तस्याम् अवस्थायाम् अस्माभिः दृश्यते अवगतं वा परन्तु गौर्यौ इति पदे दीर्घ इकारः ह्रस्वः न भवति वा न भवति किमर्थं न भवति इत्युक्ते कारणं तदेव पदान्तत्वाभावात् अत्र गौरी औ इति एतत् समुदितं पदं गौरी इति केवलम् अत्र प्रातिपदिकं प्रकृतिः अवगतं वा गौरी औ इत्येतदुभयं मिलित्वा पदं भवति यतः सुबन्तं पदं नाम गौरी इत्यस्मात् प्रथमेकवचनविवक्षायां सुप्रत्यये कृते तस्य लोपेऽपि सति नाम तत्र प्रथमेकवचने इदानीं गौरी इति प्रकृतिः औ इति प्रत्ययः एतत् समुदितं पदं भवति नाम पदं नाम मध्ये प्रकृतिः पदं नास्ति प्रत्ययः अपि पदं नास्ति खलु सुप्तिङन्तं पदं सुप्तिङन्तं पदं सुबन्तं पदं भवति सुबन्तं पदं भवति इदानीम् अत्र औ इति प्रत्ययः सुप्रत्ययः अतः तदन्तं नाम सुप्रत्ययान्तं गौरी इत्येतत् पदं केवलम् औ इति पदं नास्ति एवमेव गौरी गौरी इत्यपि पदं नास्ति अवगतं वा यदि पदान्ते इति सूत्रेणोक्तं स्यात् तर्हि अत्रापि ह्रस्वः भवेत् ह्रस्वविधानसामर्थ्यात् अत्रापि अनादेशरूपसन्धिः न प्रवर्तेत महोदय पूर्वं एतेन सूत्रेण किं भवति प्रथमं वैकल्पिकत्वेन प्रकृतिभावः भवति इति उक्तम् कुत्र चक्री अत्र इत्यत्र आम् चक्रियत्र इत्यत्र एवं तद् अभावपक्षे चक्रियत्र इति ह्रस्व इकारेण चक्रियत्र इति भवति किल तथा नास्ति तथा ह्रस्व इकारेण नास्ति दीर्घ इकारस्य यणादेशः इदानीं फणिश्रीमहोदय्य रूपं तथैव उक्तं खलु नाम चक्री तत्र वस्तुतः चक्रिन् चक्रमस्य अस्ति इत्यर्थे चक्रिन् इति प्रातिपदिकं चक्रिन् इति नकारान्तं प्रातिपदिकं तस्य प्रथमपुरुषे प्रथमा विभक्ति एकवचने चक्री इति भवति इदानीं चक्री इति एकं पदं नाम सुप्रत्ययः अस्ति तस्य लोपः अपि जातः अतः तस्य नाम प्रत्ययलक्षणेन चक्री इति पदं भवति नाम चक्री इत्यत्र ईकारः पदान्ते अस्ति अतः तस्य ईकारस्य स्थाने ह्रस्वे कृते चक्री अत्र इति रूपं सिद्धम् इदानीं चक्री अत्र इत्यत्र ह्रस्वस्य यणादेशः न भवति किमर्थं न भवति इत्युक्तौ ह्रस्वोच्चारणसामर्थ्यात् ह्रस्वविधानसामर्थ्यात् यदि अत्र यणादेशः इष्टः तदा ह्रस्वम् अविधाय एव चक्री अत्र इत्यत्र दीर्घावस्थायामेव यणि चक्रेऽत्र इति रूपं सिद्ध्यति एवं नाम ह्रस्वविधान अभावेपि अभीष्टरूपे सिद्धे ह्रस्वविधानं किमर्थम् इत्युक्ते यणादेशस्य वारणार्थम् अवगतं वा अतः चक्री अत्र इति एकं रूपं प्रथमं रूपमिदम् इदानीम् अस्य वैकल्पिकत्वेन तदभावपक्षे नाम किम् इत्युक्तौ ह्रस्वाभावपक्षे नाम दीर्घपक्षे नाम चक्री अत्र इत्यवस्थायाम् इदानीं यणादेशः ईकोयणचि इत्यनेन तेन चक्री अत्र इत्यपि सिद्ध्यति अवगतं वा अवगतम् इदानीम् अवगतम् महोदय लोके विविधव्यवहारः अस्ति इति कारणेन रूपद्वयम् उक्तं वा एवं शाकल्यस्य इति अत्र सूत्रे अस्ति खलु नाम शाकल्यः इति पाणिनेरपि प्राचीनः वैयाकरणः तस्य व्याकरणस्य अनुसारम् एतादृशद्वित्वा नाम यणादेशः अथवा एतादृशह्रस्वः भवति इति शाकल्यस्य नाम अभिप्रायणेव आं महोदय धन्यवादः तस्य अभिप्रायः एवं किमर्थम् उक्तः इत्युक्ते लोकव्यवहारे एव तत्र बीजम्
अस्तु एतावता पदान्ताः इति किं गौर्यौ इति सर्वैः अवगतं वा? आं महोदय। अनन्तरम् अनन्तरं वर्तते महोदय अत्र रूपं वक्तव्यं चेत् गौरी औ इति स्थिते इको एणचि इति सूत्रेण नास्ति इतोपि अत्र अन्यदपि सूत्रम् उच्यते अत्रैव अतः रूपम् इदानीं न किञ्चित् क्षणद्वय अनन्तरं नाम अनन्तरम् एकं सूत्रमस्ति एतत् सम्बद्धमेव सूत्रं तदपि यदा सम्पन्नं भवति ततः परं रूपं कथं वक्तव्यम् इति पश्यामः एतत् समानन्तरमेव आगच्छति। आं महोदय इत्यत्र गौर्यौ इत्यत्र व्यवहितमेव न भवति किल अतः एव वैकल्पिकत्वेन एतत् सूत्रस्य प्रभावः न भवति इति चिन्तयामि। व्यवहितं कुत्र अस्ति? उभयत्रापि अव्यवहितमेव खलु। गौरी औ इत्यस्ति, औ इति प्रत्ययः, प्रत्ययात् पूर्वमेव ईकारः वर्तते, इक् वर्तते, अव्यवहितमेव अस्ति खलु। अव्यवहितमेव अस्ति, व्यवहितम् एव न भवति इति कारणात् एव तद्वक्तुमेव पदान्त इति पदं। यत्र व्यवधानं भवति तत्र सन्धिः विकल्पेन भवति, यत्र व्यवधानं न भवति तत्र सन्धिः नित्यं भवति इति वक्तुम्। अस्तु महोदय। एवम् इदानीम् अत्र एकं वार्तिकम् अस्ति, परन्तु तद् वार्तिकम् अनन्तरं दत्तं, न समासे इत्यस्ति। न समासे इति किञ्चित् पूर्वं पठनीयं, यतः न समासे इति वार्तिकम् एतत् सूत्रसम्बद्धं। न समासे नाम समासे अयं ह्रस्वः न भवति। अवगतं वा रामकृष्णमहोदय? भवतामेव वचनं। नाम समासे अयं ह्रस्वः न भवति। वाप्याम् अश्वः इत्यस्ति। वाप्याम् अश्वः इति विग्रहवाक्यं यदा समासो भवति तदा वाप्यश्वः इति भवति। इदानीं वापी अश्व इत्यवस्थायाम् इदानीं पदान्ताः इकः इत्युक्तौ अत्र पदान्तः इक अत्र विद्यते। वापी इत्यत्र वापी इत्येकं पदं, तत्र अन्ते इक् अपि अस्ति, अतः अस्यापि ह्रस्वः प्राप्नुयात्। एवमेव अस्माभिः सुध्युपास्यः इति दृष्टम् आदौ रूपं। सुधी उपास्य इत्यत्र सुधी इत्यत्र दीर्घ ईकारः अस्ति, तदनन्तरम् उपास्यः इति असवर्णाच् अस्ति, अतः तत्रापि इको सवर्णे शाकल्यस्य ह्रस्वस्य इति ह्रस्वः भवेत्। एवमेव वापी अश्व इत्यत्रापि भवेत् इत्युक्ते न भवति। किमर्थं न भवति? न समासे। नाम समासे अयं ह्रस्वः न भवति इति निषिध्यते। अतः उभयत्रापि इकः ह्रस्वो न भवति। वाप्यश्व इति नित्यं यणादेशः प्रवर्तते, सुध्युपास्यः इत्यत्रापि नित्यं यणादेशः प्रवर्तते। अवगतं वा? सर्वैः अवगतं वा? प्रश्नः अस्ति वा कश्चित्? महोदय, तर्हि किमर्थम् एतत् वार्तिकम् अन्यत्र अस्ति? तदेव न ज्ञायते। वस्तुतः क्वचित् पुस्तकेषु एतत् पूर्वमेव अस्ति। अत्र एवम् अस्ति, मया अन्यदपि पुस्तकं दृष्टं, तत् नाम पाठभेदः एवमस्ति। क्वचित् नाम न समासे इति अत्रैव दत्तं, इको सवर्णे शाकल्यस्य इत्यत्रैव दत्तं। कौमुद्यां तु अत्रैव दीयते। कौमुद्याम् इको सवर्णे शाकल्यस्य इत्यत्रैव इदं वार्तिकमस्ति, परन्तु अत्र प्रायः एतत् नाम एडिटर् दोषः स्यात् इति अहं चिन्तयामि। वस्तुतः एतस्य अत्र सम्बन्धः तावान् नास्ति, एतत् अत्रैव भवेत्। इदानीम् एवमेव गौर्यौ इति तत्र दत्तं, क्वचित् पुस्तकेषु गौर्यौ इति तत्र न दत्तं। अत्र गौर्यौ इति अस्ति, पश्यन्तु, अचोरहाभ्यां द्वे इति सूत्र अनन्तरं तत्र दत्तं। यतः इदानीं प्रसङ्गः कश्चन अस्ति, नाम गौरी औ इत्यवस्थायाम् इदानीं सूत्रम् उच्यते अचोरहाभ्यां द्वे इति। अचोरहाभ्यां द्वे, अचः इति पञ्चम्यन्तं पदं, रहाभ्याम् इत्यपि पञ्चम्यन्तं पदम्। अचः इति पञ्चम्यन्तं पदमिति कृत्वा तस्मादित्युत्तरस्य इति परिभाषया उत्तरस्य इति लभ्यते। तदुत्तरस्य इति पदं द्विवचनान्ततया विपरिणम्यते, यतः रहाभ्याम् इति द्विवचनान्ते वर्तते। अतः अचः पराभ्याम् इत्यर्थो भवति। अवगतं वा? अचः पराभ्यां रेफहकाराभ्यां, नाम रा इत्यनेन रेफः गृह्यते,
हा इत्यनेन हकारः गृह्यते अचः पराभ्यां रेफः हकाराभ्याम् इत्यर्थः लभ्यते। इदानीं रहाभ्याम् इत्यपि पञ्चम्यन्तं पदम् अतः पुनः तस्मात् इत्युत्तरस्य इति परिभाष्य उत्तरस्य इति लभ्यते। अचः पराभ्यां रेफाकाराभ्यां परस्य उत्तरस्य इति लभ्यते। एवमेव अस्मिन् सूत्रे यरोनुनासिके नुनासिको वा इति सूत्रात् यरः इति पदम् अनुवर्तते। तेन यरः इति उत्तरस्य इत्यत्र अन्वयति। तेन अचः पराभ्यां रेफहकाराभ्याम् उत्तरस्य यरः यरः इति षष्ठ्यन्तं पदम् अतः षष्ठी स्थाने योग इति सूत्रात् स्थाने इति लभ्यते। तेन यरः स्थाने इति लभ्यते। अवगतं वा? अचः पराभ्यां रेफहकाराभ्यां परस्य यरः स्थाने किं भवति इत्युक्ते द्वे द्वे नाम द्वित्वं भवति। नाम अनचिच इत्यत्र यथा द्वित्वम् अस्माभिः दृष्टम् एवमेव अत्रापि द्वित्वं भवति। इदानीम् अत्र पश्यन्तु गौरी औ इत्यत्र इदानीं गौरी इत्यत्र ईकारस्य नाम पदान्तत्व अभावात् अयं निषेधः नाम ह्रस्वविधानं नास्ति। अतः इको एणचि सूत्रे ण्यनादेशः प्रवर्तते। तेन गौरुयु औ इति सम्पद्यते यणादेशे सति गौरुयु औ इत्यवस्थायाम् इदानीं प्रकृतसूत्रेण अचोरहाभ्यां द्वे इत्यनेन यकारस्य द्वित्वम् अच नाम गौ इत्यत्र औकारः अच् ततः परं विद्यमानः हल् इत्युक्तौ रेफः ततः परं रेफः अत्र विद्यते अचः रहाभ्यां नाम अचः पराभ्यां रेफाकाराभ्यां परस्य यरः नाम गौ इत्यत्र औकारः अच् ततः परः रेफः इत्युक्तौ गौर् इत्यत्र रेफः ततः परस्य यरः नाम यकारस्य प्रकृते यकारस्य द्वित्वं भवति। द्वे भवतः द्वित्वं भवति। तेन गौर् यु औ संहितोच्चारणे गौर्यौ इत्येव भवति। अवगतं वा? अवगतं वा सर्वे? महोदय मया किञ्चित् न अवगतम्। अचः पराभ्याम् इति किमर्थम् उक्तम्? अचः पराभ्यां रेफहकाराभ्याम् इत्युक्ते प्रथमम् अच् भवति ततः परं रेफहकाराः हकारः वा भवति। तथा किमर्थम् अस्माभिः स्वीकर्तव्यम् इति न अवगतम्। अन्यथा कथं स्वीक्रियते? इदानीं तथा न स्वीकृतम्। अचः परस्य वा न अचः परस्य वा रेपस्य परः वा अथवा हकारस्य परः वा इति किमर्थं न स्वीकर्तव्यम्? इदानीम् अस्मिन् सूत्रे पदानि कथं सन्ति? अचः रहाभ्यां द्वे इति सन्ति। यरोनुनासिके नुनासिको वा इत्यस्मात् यरः इत्यागतम्। इदानीम् अचः रहाभ्यां यरः द्वे इति वाक्यं लब्धम् अनुवृत्य। अचः रहाभ्यां यरः द्वे इति लब्धम्। इदानीम् अचः इति कस्यां विभक्तौ अस्ति इति प्रश्नः। इदानीं कस्यां विभक्तौ अस्ति इत्यस्य द्वितीया विभक्तिः अत्र अस्ति इत्युक्तौ अन्वयः नैव घटते। अवगतं वा? द्वितीयायां स्वीकृतायाम् अर्थः वक्तुं नैव शक्यते। एवं षष्ठ्यां स्वीकृतायामपि अर्थः वक्तुं नैव शक्यते। अचः स्थाने द्वित्वं भवति इत्युक्तम्। एवं सति यरः इत्यस्य अनुवृत्तिः व्यर्था यदि उक्तं स्यात्। अचः स्थाने द्वित्वं भवति इत्युक्तं सति इत्यर्थः यदि उच्येत तर्हि यरः इत्यस्य अनुवृत्तिः किमर्थं? परन्तु अनुवृत्तिः अस्ति, स्वरितोच्चारणमस्ति तत्रापि। अतः स्वरितोच्चारणसामर्थ्यात् यरः इत्यस्य अनुवृत्तिसामर्थ्यात् अचः इति पदं द्वितीया बहुवचनान्तं नास्ति, प्रथमा बहुवचनान्तमपि नास्ति। यतः द्वित्वमपि उच्यते, अचः द्वित्वं नाम अचः द्विरुच्चारणेन प्रयोजनं किमपि नास्ति। अतः अन्वयासम्भवात् प्रथमा द्विवचनमपि नास्ति,
द्वितीया प्रथमा बहुवचनमपि नास्ति, द्वितीया बहुवचनमपि नास्ति, षष्ठी बहुवचनमपि नास्ति। इदानीं सम्भवः कस्य वर्तते? पञ्चम्यन्तस्यैव सम्भवः अस्ति। पञ्चमी अन्तः इति सिद्धं महोदय, इति एवम्। अवगतं। इदानीम् अनन्तरं परन्तु अचः कुत्र अस्ति? अचः यरः पूर्वे अस्ति वा अथवा अचः? तथा नास्ति। इदानीं पश्यन्तु, प्रथमम् अच्, तदनन्तरं रेफः वा हकारो वा, तदनन्तरं यर्। अच्, रेफः वा हकारो वा, अनन्तरं यर्। अवगतं वा? महोदय अनुपूर्वीं कुर्वन्तु, अत्र आगच्छति। गौरी औ इत्यवस्थायां गौरी इत्यत्र ईकारस्य स्थाने यणादेशः कृतः इको यणचि इति सूत्रेण, तेन गौरुयु औ इत्यस्ति। गौरुयु गौ इत्यत्र औकारः अच्, तदनन्तरं विद्यते रेफः। इदानीम् अचः परः रेफः इत्युक्तौ द्वितीयः, तस्मात् रेफात् परः यर् नाम यणादेशेन लब्धः यकारः। अवगतं वा? त्रयः अपि अत्र लब्धः वा न वा? अच प्रथमम् गौ इत्यत्र औकारः अच्, तदनन्तरं गौर् इत्यत्र रेफः, तदनन्तरं यण् यर्। अवगतं वा? अचः परात् रेफात् परस्य यरः। एवम् एकवचने प्रथमं वदामः, तदा भवतां स्पष्टं भवेत्। अचः परात् रेफात् परस्य यरः स्थाने द्वित्वं भवति इति। इदानीम् एकेन वाक्येन, नाम रेफमेव स्वीकृत्य वाक्यम् उक्तम् इदानीम्। अवगतं वा महोदय? आं महोदय। अवगतं वा? आम् अवगतम् महोदय। षष्ठी स्थाने योगः इति अस्ति खलु महोदय? अस्ति। अचः इति षष्ठी विभक्त्याम् अस्ति खलु? नास्ति। अचः इति अच् शब्दः भवता पठितः वा न वा? न पठितम्। अच् शब्दः षष्ठी विभक्त्यामपि अचः इत्येव भवति अच् शब्दे, परन्तु इदानीम् अत्र षष्ट्यन्तं नास्ति, पञ्चम्यन्तं। किमर्थं षष्ट्यन्तं नास्ति इत्युक्ते इतः पूर्वं कारणम् उक्तं। यरः इति अनुवृत्तं, तत्र यरः इति षष्ट्यन्तम् अस्ति, षष्ट्यन्तद्वयस्य अत्र सम्भवे अन्वयः न घटते। आं महोदय। तौ षष्ठ्यन्तपदौ अस्ति तर्हि एकः विशेषः भवति, अन्यः विशेष्यं। यत्र अन्वयस्य सम्भवः अस्ति तत्र एवम् उच्यते, परन्तु अत्र अन्वयसम्भवः नास्ति। अचः इति षष्ट्यन्तत्वेन स्वीकृते अन्वयसम्भवः नास्ति। आं महोदय, आम्। अतः अचः इति पदं पञ्चम्यन्तम्। अतः अचः उत्तरस्य रेफस्य अचः नाम तदपि पञ्चम्यां रेफात् इति पञ्चम्याम् अस्ति इति कृत्वा अत्र उत्तरपदमपि पञ्चम्यां रूपान्तरं प्राप्नोति। तेन अचः उत्तरात् रेफात् परस्य यरः स्थाने यण् भवति इति एकं वाक्यम्। अचः उत्तरात् रेफात् परस्य यरः स्थाने यण् भवति, एतद् रेफांशं स्वीकृत्य उक्तम्। इदानीम् अचः उत्तरात् हकारात् परस्य यरः स्थाने द्वित्वं भवति इति हकारांशं स्वीकृत्य उक्तं वाक्यं। वाक्यद्वयम् अवगतं वा? आं महोदय। एतदपि वैकल्पिकत्वेन भवति इति कृत्वा गौर्या यकारस्य द्वित्वमपि शुद्धं रूपमेव वा महोदय? आम्, एवं यकारद्वयघटितं रूपं साधु, एकयकारयुक्तमपि रूपं साधु। सर्वैः अवगतं वा? परन्तु द्वित्वेन कुत्रापि मया न दृष्टं। दृष्टमित्युक्तौ लोकव्यवहारे इमे प्रयोगाः एवं लुप्ताः, लुप्यमानाः अपि सन्ति। अस्तु महोदय। नाम प्राचीनपुस्तकानि भवन्तः पश्यन्तु, तत्र नाम यकारद्वयरूपमेव भवति। क्वचित् वैकल्पिकत्वम् इति कृत्वा तदपि साधु, एतदपि साधु, कुत्रापि असाधुत्वं तु नास्ति। अस्तु महोदय।
अचोरहाभ्यां द्वे अचः पराभ्यां रेफहकाराभ्यां परस्य यरः द्वे वा स्तः गौर्यौ। इदानीं फणिश्री महोदय गौर्यौ रूपं वदति वा? आं महोदय प्रयत्नं। गौरी औ इति स्थिते इको एणचि इति सूत्रेण नित्ये ईकारस्य स्थाने औकारे रूपे अचि परे यकारादेशे कृते गौर्य औ इति जाते अचोरहाभ्यां द्वे इति सूत्रेण यकारस्य द्वित्वे कृते। अत्र वक्तव्यं वा महोदय? यकारस्य वैकल्पिकत्वेन द्वित्वे कृते यकारस्य वैकल्पिकत्वेन द्वित्वे कृते गौर्य औ इति जाते संहितायां गौर्यौ इति रूपं सिद्ध्यति। अचोरहाभ्याम् इति सूत्रस्य वैकल्पिकत्वेन। सम्यक् वा महोदय? एवम् एवम्। अचोरहाभ्यां द्वे इति सूत्रस्य वैकल्पिकेन वैकल्पिकत्वेन इतः पूर्वं सम्यगेव उक्तवती भवती, तदा वैकल्पिकत्वेन इत्युक्तवती। किञ्चित् भयः अस्ति महोदय। मास्तु, भयं किमर्थम्? अचोरहाभ्यां द्वे इति सूत्रस्य वैकल्पिकत्वेन यकारस्य तदभावपक्षे वैकल्पिकत्वेन तदभावपक्षे गौर्यौ संहितायां गौर्यौ इति च रूपं सिद्ध्यति। एवं सर्वैः अवगतं वा? प्रश्नः अस्ति वा? अवगतं महोदय। अनन्तरं सूत्रमस्ति ऋत्यकः। ऋत्यकः इदानीं प्रकृत्या इत्यनुवर्तते, प्रकृत्यान्तः पादमित्यस्मात् तेन ऋतिपरे आकः प्रकृत्या भवन्ति। नाम ऋति नाम ह्रस्वऋकारः, नाम ऋत् नाम ह्रस्वऋकारः, ऋति नाम ह्रस्वऋकारे परे अव्यवहितपूर्वः अकः प्रकृत्या भवन्ति, नाम स्वभावावस्थायामेव भवन्ति, केनापि कारणेन रूपान्तरं नैव प्राप्नुवन्ति इत्यर्थः। एवञ्च सर्वैः अवगतं वा न वा एतावता? तदनन्तरम् एकम् उदाहरणं पश्यामः। ऋतिपरे पदान्ताः अकः प्राग्वत्वा, नाम प्रकृतिवत् भवन्ति, प्रकृत्या भवन्ति। प्राग्वत् नाम इतः पूर्वं प्राक् तदेव उक्तं, प्रकृतिभावः उक्तः, तद्वदेव ऋतिपरेऽपि अकः प्रकृतिवत् भवन्ति। नाम प्रकृतिवत् भवन्ति इत्युक्ते स्वामेव आकृतिं संस्थाप्य तिष्ठन्ति, रूपान्तरत्वेन नैव विपरिणमन्ति इति। महोदय अत्र वा अस्ति, अत्र वा इति वैकल्पिकत्वेन इति वा? एवम् एवम् अवगतं वा? ब्रह्म ऋषि इत्यस्ति। ब्रह्म ऋषि इत्यत्र ऋषि इत्यत्र ऋकारः अस्ति, अयं ह्रस्वः, तादृशह्रस्वे ऋकारे परे तस्माद् अव्यवहितपूर्वः अक् नाम ब्रह्म इत्यत्र अकारः सः प्रकृत्या भवति, नाम रूपान्तरं नैव प्राप्नोति, तेन ब्रह्म ऋषिः इत्येव रूपं सिद्ध्यति। तदभावपक्षे नाम अस्य वैकल्पिकत्वेन तदभावपक्षे आद्गुणः इति सूत्रेण गुणे, अकारे एकादेशे, पुरण्रपरः इति सूत्रेण रपरत्वे च ब्रह्मर्षिः इत्यपि रूपं सिद्ध्यति। अवगतं वा सर्वैः? रूपं वदति वा? ब्रह्म ऋषिः ब्रह्मर्षिः कथं वक्तव्यम्? आं महोदय, ब्रह्म ऋषि इति स्थिते इदानीं प्रथमम् आरम्भः इति तथा नास्ति। इदानीं किं सूत्रं प्रथमं प्रवर्तेत? अकारात् परं कः वर्णः अस्ति? ऋकारः। अतः पुरण्ड्रपरः इति। तस्मात् पूर्वम् आं महोदय, आद्गुणः इति सूत्रात् अकार सूत्रेण महोदय, आद्गुणः इति सूत्रेण अकार ऋकारयोः स्थाने अकारादेशे प्राप्ते
इदानीं ब्रह्मर्षिः इति रूपं वदामि वा महोदय ब्रह्म ऋषिः इति रूपं वदामि प्रथमं ब्रह्म ऋषिः इति उक्त्वा आं महोदय तदनन्तरं ब्रह्मर्षि इति वक्तव्यम्। आं महोदय तं बाधित्वा ब्रह्म आं महोदय ब्रह्म षिः इति स्थिते किं किं पुनः तत् अकारः अकारप्राप्तिः अभूत् खलु महोदय कुत्र आकारप्राप्तिः अभूत्? न पुनः पुनः आरम्भात् पुनरेकवारम्। आद्गुणः इति सूत्रेण हा आद्गुणः इति सूत्रेण अकार ऋकारयोः स्थाने गुणे प्राप्ते तं बाधित्वा ऋत्वकः ऋत्यकः इति सूत्रेण प्रकृतिभावे प्रकृति वैकल्पिकत्वेन प्रकृतिभावे ब्रह्म ऋषि गुणस्य निषेधे आं महोदय वैकल्पिकत्वेन प्रकृतिभावे गुणस्य निषेधे ब्रह्म ऋषि प्रकृतिभावे इति न वक्तव्यं प्रकृतिभावे इत्येव यतः तत्र रेफांशः सम्यक् न उच्चार्यः यदि प्रकृतिभावः इत्युच्यते तर्हि तत्र रेफांशस्य प्राधान्यं परन्तु अत्र ऋकारः अस्ति ऋकारस्य च रेफस्य च भेदः कः इत्युक्तौ अयमेव ऋकारोच्चारणकाले कुत्रापि वायोः नाम आघातः वा व्यवधानं वा न भवेत् प्रकृतिः इति सामान्यम् उच्चारणं रेफोच्चारणकाले वायु व्यवधानं भवति वायोः बहिरानयनं सम्यक् न भवति क्वचित् नाम व्यवधानं भूत्वा एव वायुः बहिरागच्छति व्यवहितो भूत्वा आगच्छति अवगतं वा अतः प्रकृतिभावे इत्येव प्रकृति इत्युच्चारे उच्चारणसमये वायोः बहिरानयनम् अनायासमस्ति खलु आं महोदय आं प्रकृतिभावे गुणे निषेधे ब्रह्म ऋषि इति जाते गुणस्य निषेधे ब्रह्म ऋषि इति जाते विशिष्टात् सुबाधिकार्येषु कृतेषु ब्रह्म ऋषिः इति रूपं सिद्ध्यति उत्तमं ऋत्यकः इति सूत्रस्य प्रकृतिभावस्य वैकल्पिकस्य इति प्रकृतिभावस्य इत्युच्यते तर्हि सूत्रेण विहितस्य प्रकृतिभावस्य महोदय इति ऋत्यकः इति सूत्रस्य विहितस्य प्रकृतिभावस्य तथा नास्ति सूत्रस्य विहितस्य प्रकृतिभावस्य इत्युक्तौ वाक्ये अन्वयः न भवति अन्यथा प्रकृतिभावस्य इति मास्तु इति सूत्रस्य वैकल्पिकत्वेन तत् पर्याप्तं यदा कार्यमुच्यते तत् कार्यं केन विहितम् इत्यत्र आकाङ्क्षा भवति अतः इति सूत्रेण विहितस्य प्रकृतिभावस्य इति वक्तव्यम् आं महोदय इति सूत्रेण विहितस्य प्रकृतिभावस्य वैकल्पिकत्वेन तदभावपक्षे इदानीं ब्रह्म ऋषि इति जाते अकार ऋकारयोः इदानीं गुणः वक्तव्यः खलु आद्गुणः आद्गुणः आं महोदय आद्गुणः इति सूत्रेण अकार ऋकारयोः स्थाने अकार आदेशः अकारे एकादेशे पुरण्डपरः इति सूत्रेण रपरत्वे च कृते ब्रह्मर्षि इति जाते विशिष्टात् सुबादिषु कार्येषु कृतेषु ब्रह्मर्षिः इति रूपं सिद्ध्यति एवं जयलक्ष्मीः महोदय भवती समये किमर्थं नागता समये आगन्तव्यं खलु आं महोदय कारणान्तराणि न वक्तव्यानि कारणान्तराणि बहूनि भवन्ति आं महोदय श्वः प्रभृतिसमये आगमिष्यामि महोदय इदानीं रूपं वद ब्रह्म ऋषि इति स्थिते
आद्गुणः इत्यनेन सूत्रेण गुणे प्राप्ते तं बाधित्वा रुत्यकः इत्यनेन सूत्रेण प्रकृतिभावे कृतप्रगृह्य अचिनित्यम् इत्यनेन पुनः तत् रुत्यकः किमर्थम्? इत्यनेन रुत्यकः इत्यनेन सूत्रेण प्रकृतिभावे ब्रह्म ऋषिति स्थिते इति जाते सुबादिकार्येषु कृतेषु ब्रह्म ऋषिः इति रूपं सिद्ध्यति। रुत्यकः इत्यनेन सूत्रेण प्रकृतिभावस्य वैकल्पिकत्वेन इत्यनेन सूत्रेण विहितस्य प्रकृतिभावस्य इत्यनेन सूत्रेण विहितस्य प्रकृतिभावस्य वैकल्पिकत्वेन तदभावपक्षे आद्गुणः इत्यनेन सूत्रेण गुणे उरण्रपरः इत्यनेन सूत्रेण रपरत्वे च कृते ब्रह्मर्षि इति जाते सुवादिकार्येषु कृतेषु ब्रह्मर्षिः इति रूपं सिद्ध्यति इति च रूपं सिद्ध्यति। इति च रूपं सिद्ध्यति। एवं सर्वैः अवगतं वा? रामकृष्णमहोदय भवन्तः एकवारं वदन्ति वा? आं महोदय। ब्रह्म ऋषि इति स्थिते आद्गुणः इति सूत्रेण अकारस्य गुणे प्राप्ते तं बाधित्वा ऋकारयोः गुणः उभयोः प्रवर्तते खलु? आम्, अकार ऋकारयोः गुणे प्राप्ते कार ऋकारयोः स्थाने गुणे प्राप्ते तं बाधित्वा रुत्यकः इति सूत्रेण वैकल्पिकत्वेन प्रकृतिभावे ब्रह्म ऋषि इति जाते शुभादिकार्येषु कृतेषु ब्रह्म ऋषिः इति रूपं सिद्ध्यति। ऋत्यकः इति सूत्रेण वैकल्पिकत्वेन सूत्रस्य वैकल्पिकत्वेन इदानीं वाक्ये अन्वयः द्रष्टव्यः। सूत्रेण इति उच्यते तर्हि वाक्ये अन्वयः न घटते। ऋत्यकः इत्यनेन सूत्रेण इति न वक्तव्यं वा? सूत्रेण वक्तुं शक्यते, परन्तु तदनुगुणं पदान्तरं वक्तव्यम्। अस्तु, सूत्रेण विहितस्य प्रकृतिभावस्य तदभावपक्षे वैकल्पिकत्वेन तदभावपक्षे एतद् वस्तुतः एकं चङ्क् अस्ति महोदय, भवन्तः चङ्क् इति जानन्ति खलु? एतद् एवमेव वक्तव्यम्। एतस्य कुत्रापि व्याघातः भवति तर्हि तद् न शोभते। अस्तु अस्तु महोदय, तस्मिन् विषये किञ्चिदपि मया अधीतव्यम्। अस्तु, अभ्यासः कर्तव्यः तावदेव। भवती ज्ञायते, परन्तु समये मुखात् आगन्तव्यं। तदर्थम् एकमेव कारणमस्ति, तत् वक्तव्यं तावदेव। बहुवारं शृण्वन्ति चेदपि प्रयोजनं नास्ति, वक्तव्यमेव। अस्तु महोदय, वैकल्पिकत्वेन तदभावपक्षे आद्गुणः इति सूत्रेण गुणे अकारे एकादेशे उरण्रपरः इति सूत्रेण रपरत्वे कृते शुभादिकार्येषु कृतेषु ब्रह्मर्षिः इति च रूपं सिद्ध्यति। एवं श्वः किं भवन्तः विरामं स्वीकर्तुम् इच्छन्ति वा? यतः अस्माभिः प्रतिदिनं कक्षा स्वीक्रियते। भवतां समस्या भवति वा न वा अहं न जानामि। समस्या नास्ति चेत् अत्युत्तमं। यदि भवन्तः इच्छन्ति एकं दिनं वा कदाचित् अस्माकं विरामः भवितुमर्हति। अवगतं वा? अस्तु महोदय। आं महोदय। श्वः विरामो भवतु, ततः परं परश्वः आरभ्य पुनः हल् सन्धिं पश्यामः। जयलक्ष्मीः समये आगच्छेत्।
महोदय एकः महोदय। आं प्रश्नः महोदय। अस्ति। कः प्रश्नः? इत्यत्र एतस्मिन् सूत्रे शाकल्यस्य मते इति न उक्तं, परन्तु इकारो इको सवर्णे शाकल्यस्य ह्रस्वस्य इति पूर्वसूत्रमस्ति एतस्य। अतः तत्र शाकल्यस्य मते इति उक्तम्। अत्रापि शाकल्यस्य मते एव द्वित्वं वा अथवा तत् न अनुवर्तते वा? शाकल्यस्य इत्यनुवर्तते इति कृत्वा वा इत्युक्तम्। अन्यथा तत्र अन्यस्मात् सूत्रात् वा इति तु नानुवर्तते। यतः इको सवर्णे शाकल्यस्य ह्रस्वश्च इति सूत्र अनन्तरमेव एतत् सूत्रमस्ति। अतः शाकल्यस्य इति अपि अत्र आगच्छति वा, अनुवर्तति वा? एवम् एवं शाकल्यस्य आचार्यस्य अभिप्रायेण भवति इति कृत्वा तदभावपक्षे न भवति इत्यर्थो अस्ति इति कृत्वा विकल्पार्थः। ऋत्यकः इत्यत्रापि। अन्यथा एकं क्षणम्, इदानीं क्वचित् सूत्रेषु किं भवति, अन्यस्मात् सूत्रात् वाग्ग्रहणं वर्तते चेदपि पाणिनिमहर्षिणा नामोच्चारणं क्रियते अन्यस्य वैयाकरणस्य। तत्र किमुच्यते नाम तस्य आचार्यस्य स्मरणार्थं केवलं नाम स्मरणार्थं नाम स्मरणेन ते गौरव दर्शनार्थमेव तन्नाम उच्चारितम् इत्युच्यते। इदानीं इको सवर्णे शाकल्यस्य ह्रस्वश्च इत्यत्र वा इति अन्यस्मात् सूत्रात् अनुवर्तते तर्हि वा इति नाम वा इति पदेन विकल्पलाभे सति शाकल्यपदग्रहणं पूजार्थम् इति भवति। एवमपि अस्ति, बहुत्र एवम् उच्यते। यत्र अन्यस्मात् सूत्रात् वा इत्यादीनाम् अनुवृत्तिः नास्ति अत्रैव नामग्रहणं क्रियते तत्र विकल्पार्थम् इत्युच्यते। अवगतं वा महोदय? आं महोदय। अतः तत्र वदतु महोदय। अनन्तरं कृपया विवरणं ददातु महोदय, अनन्तरं पृच्छामि। एवम् अत्र वा इति अनुवर्तते वा न वा इति अहं किञ्चित् पुस्तकान्तरं पश्यन् अस्मि। यावती भवत्याः प्रश्नो भवतु, अहं क्षणद्वये तदपि वदामि। महोदय, अचोरहाभ्यां द्वे इति अष्टमाध्याये चतुर्थपादे सूत्रमस्ति किल, अत्र पूर्वत्र सिद्धम् इति अधिकारसूत्रमस्ति किल, अत्र तदपि वक्तव्यं वा अनन्तरम् आगच्छति वा? इदानीं असिद्धत्वं नास्ति, यतः इदानीं द्वित्वकार्यं सर्वान्ते कृतं, द्वित्वकार्य अनन्तरम् अस्माभिः यत्किञ्चित् कार्यं न क्रियते। परन्तु पूर्वत्र सिद्धं यानि सूत्राणि सन्ति अत्र पूर्वत्र सिद्धम् इति अधिकारसूत्रमस्ति किल महोदय, अत्र अधिकारः न वर्तते वा? पूर्वत्रासिद्धम् इति अधिकारः अस्ति, परन्तु यत्र प्रयोजनमस्ति तत्रैव वक्तव्यम्। इदानीम् अत्र असिद्धत्वकथनेन प्रयोजनं किम् अस्ति? अहं न जानामि महोदय। नास्ति। असिद्धत्वस्य नाम एतत् कार्यकरणसमये एतत् कार्यम् असिद्धं भवति इत्युक्तौ तत्र नाम कार्यान्तरवारणं वा कार्यान्तरप्राप्तिः वा किमपि भवेत् खलु। कार्यान्तरवारणमपि नास्ति, कार्यान्तरप्राप्तिरपि नास्ति इत्युक्तौ तेन प्रयोजनं किमपि नास्ति इति कृत्वा तन्नोच्यते। अष्टमाध्याये चतुर्थपादे किमर्थं दत्तं महोदय? किं भगवता पाणिना अत्र अष्टमाध्याये चतुर्थपादे दत्तं किल, अत्र प्रयोजनं भवति चेदेव भगवता दत्तं भवति किल। न प्रकृत उदाहरणे सर्वात्मप्रयोजनं नास्ति इति किमर्थं मया उच्यते? प्रकृत उदाहरणानुसारम् अहं वदामि। अवगतं वा? सर्वदा प्रयोजनं नास्ति इति मम तात्पर्यं नास्ति। आं महोदय।
महोदय असिद्धम् इत्युक्तौ प्राप्तिः न भवति इति वा अथवा कार्यमेव न भवति इति वा? एतत् शास्त्रदृष्ट्या तत् सूत्रमेव नास्ति इति। अस्तु। नाम षष्ठाध्याय्यां यत्किञ्चित् सूत्रमस्ति तत् सूत्रदृष्ट्या त्रैपादिकानि सूत्राण्येव न सन्ति। न सन्ति इति कृत्वा को लाभः महोदय? न सन्ति इत्युक्तौ कः अर्थः? अर्थः उक्तः खलु हर इह इत्यत्र। इदानीम् आद्गुणः इति गुणः प्रवर्तेत। आद्गुणः इति आकार अनन्तरम् इकारः अस्ति इति कृत्वा इकाररूप अच अस्ति इति कृत्वा आद्गुणः इति सूत्रेण गुणः प्रवर्तेत। इदं गुणविधायकं सूत्रं षष्ठे अध्याये अस्ति। अत्र यकारलोपविधायकं सूत्रम् अष्टमे अध्याये अस्ति। नाम गुणरूपे कार्ये कर्तव्य। नाम षष्ठाध्यायीस्थ आद्गुणः इति सूत्रदृष्ट्या त्रैपादिकं लोपशाकल्यस्य इति सूत्रमेव नास्ति। यदा सूत्रमेव न भवति आद्गुणः इति सूत्र समयानुसारम् अस्माकं चिन्तनं किं भवति? हर इह इति नास्ति अत्र स्थितिः, हरयु इह इत्येव अस्ति। यदा हरयु इह इत्येव भवति अकार इकारयोः मध्ये यकारेण व्यवधानमस्ति इति कृत्वा गुणस्य प्रसक्तिरेव न भवति। गुणस्य प्रसक्तिरेव न भवति इति कृत्वा गुणः वार्यते। अवगतं वा? यदा गुणस्य प्रसक्तिः भवति तदा गुणः भवति। यदा गुणस्य नाम आकार अचां यदा अव्यवहितोच्चारणं भवितुमर्हति तदा गुणः। अव्यवहितोच्चारणं नाम मध्ये यः कश्चित् वर्णः नास्ति तर्हि एव सम्भवति खलु। आकार अचोः अव्यवहितोच्चारणम्। इदानीम् आकार इकाररूप अचोः यकाररूपवर्णेन व्यवधानमस्ति। व्यवधानमस्ति इत्युक्तौ तत्र सम्भवतः नास्ति, परन्तु आद्गुणः इति सूत्रदृष्ट्या अस्ति। तत्र वस्तुतः यकारः नास्ति, यकारस्य लोपः प्रवृत्तः, परन्तु लोपे कृतेपि अत्र तथा भवति। अवगतं वा? आद्गुणः इति सूत्रदृष्ट्या तदर्थं पिशाचन्यायः अस्माभिः उक्तः। पिशाचः तत्र वर्तते, परन्तु पिशाचः तत्र अस्ति इति न ज्ञायते। अवगतं वा? अस्तु महोदय। धन्यवादः महोदय। धन्यवादः महोदय। अस्तु, श्वः कक्षा मास्तु तर्हि, परश्वः मिलामः।